ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र कारकप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे 32 पाठाः गतपाठः प्रवृत्तः। अस्मिन् 32 पाठे तत्र आदौ वयं सूत्रं पठितवन्तः। नैव वार्तिकं पठितमस्माभिः। अज्वरिसन्ताप्योरिति वक्तव्यं। तत्र रुजार्थानां भाववचनानाम् अज्वरेः इति अज्वरेः इत्येतस्य स्थाने अज्वरिसन्ताप्योरिति वक्तव्यमिति उक्तं। तत्र ईषदिव व्याख्यागतः विशेषः अवशिष्यते स्म। तत्र उक्तम् अत्राज्वरिसन्ताप्योः इत्यनुक्तौ तु रुजार्थानां भाववचनानां कर्मणिशेषे चौरशब्दात् षष्ठी स्यादिति अतिव्याप्तिं दर्शयितुमाह रोगकर्तृकं चौरसम्बन्धे ज्वरादिकम् इत्यर्थः इति तत्र पठितम्। ततः अग्रिमं सूत्रं तत्र अस्माभिः पठितम् आशिषिनाथः इति। तत्र तस्य अर्थः दृष्टः यत् आशीरर्थस्य नाथतेः शेषे कर्मणि षष्ठी स्यात् इति। सर्पिषो नाथनम् इति उदाहरणं दृष्टम्। आशिषि इति किं प्रत्युदाहरणं दृष्टं। माणवकनाथनम् अत्र आशीर्वादार्थः नास्ति, अतः तत्सम्बन्धिनी याज्ञा इत्यर्थः इति तत्र पठितम्। ततः जासिनि प्रहणनाटक्राथभिषां हिंसायाम् इति सूत्रं पठितम्। हिंसार्थानाम् येषां शेषे कर्मणि षष्ठी स्यात् इति सूत्रस्य अर्थः दृष्टः। चौरस्य उज्जासनम् इति उदाहरणं दृष्टं। पुनश्च तत्र उक्तं निप्रौ संहतौ विपर्यस्तौ व्यस्तौ वा। चोरस्य निप्रहणम् अथवा चोरस्य प्रणिहननम् अथवा चोरस्य निहननम् अथवा चोरस्य प्रहणनम् इमानि उदाहरणानि दृष्टानि। ततः तत्र नटधातुसम्बद्धं चौरस्य उन्नाटनं, क्रथधातोः सम्बद्धं चौरस्य क्राथनं, वृषलस्य पेषणम् इत्यादीनि उदाहरणानि दृष्टानि। ततः हिंसायां किं धानापेषणं तत्र हिंसार्थः नास्ति, अतः कृत्वा षष्ठी न भवति। तदनन्तरं व्यवहृपणोः समर्थयोः इति सूत्रं पठितम्। अत्र शेषे कर्मणि षष्ठी स्यात् इति अर्थः दृष्टः। ततः द्यूते क्रयविक्रयव्यवहारे च अनयोः तुल्यार्थता इत्युक्तम्। शतस्य व्यवहरणं पणनं वा इति अर्थः दृष्टः। ततः समर्थयोः किम् इत्युक्तम्। शलाकाव्यवहारः गणना इत्यर्थः। नाम अत्र तुल्यार्थता नास्ति, अतः। ततः ब्राह्मणपणनम् इति अन्यत् प्रत्युदाहरणं दृष्टं। तत्र स्तुतिः इति अर्थः, नाम ब्राह्मणस्य स्तुतिः इति अर्थः उक्तः। ततः दिवस्तदर्थस्य इति सूत्रम् अस्माभिः पठितं। तस्य उदाहरणं दृष्टं यत् द्यूतार्थस्य क्रयविक्रयरूपव्यवहारार्थस्य च दिवः कर्मणि षष्ठी स्यात् इति। शतस्य दीव्यति इति उदाहरणं तत्र दृष्टं। तदर्थस्य किं ब्राह्मणं दीव्यति स्तौतीत्यर्थः इति पठितम्। ततः अग्रिमं
सूत्रम् अस्माभिः पठितं विभाषोपसर्गे इति। तस्य सूत्रस्य अर्थः दृष्टः। यत् उपसर्गस्य नाम गतसूत्रे यदुक्तं दिवस्तदर्थस्य तत्र यदि उपसर्गः भवति तदा विकल्पेन कार्यं भवति, विकल्पेन षष्ठी विभक्तिः भवति कर्मणि। अतः शतस्य शतं वा प्रतिदीव्यति इति विकल्पेन विभक्तिविधानं भवति। शतस्य प्रतिदीव्यति, शतं प्रतिदीव्यति इति उभयथापि प्रयोगः शक्यते इति भावः। ततः अग्रे सूत्रम् अस्माभिः पठितं प्रेष्य ब्रुवोर्हविषो देवता सम्प्रदाने इति। तत्र इदं सूत्रं पठ्यमानं वर्तते। अस्य सूत्रस्य अर्थः दृष्टः यत् देवतासम्प्रदानके अर्थे वर्तमानयोः प्रेष्य ब्रुवोः कर्मणो हविषः वाचकात् शब्दात् षष्ठी स्यात् इति। एवं खलु। ततः अग्रे उदाहरणं दृष्टम् अग्नये छागस्य हविषो वपायामेदसः प्रेष्य ब्रूहि वा इति। अस्मिन् उदाहरणे वाक्यद्वयं सम्भवति। नाम अग्नये छागस्य हविषो वपायामेदसः प्रेष्य इत्येकम्, अग्नये छागस्य हविषो वपायाः मेदसः अनुब्रूहि इति च वाक्यान्तरं तत्र भवति। समीचीनं। तत्र प्रकृते अस्माभिः विचारविमर्शः कश्चन क्रियमाणः वर्तते। उदाहरणे छागस्य इति तु सम्बन्धषष्ठी भवति। हविषः वपायः मेदसः इत्यत्र या षष्ठी श्रूयमाणा वर्तते सा षष्ठी कर्मणि षष्ठी भवति इति। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थं पठिताः। अग्नये छागस्येति मैत्रावरुणं प्रति अध्वर्युकर्तृकोऽयं सम्प्रैषः इत्युक्तं। ततः हे मैत्रावरुण, अग्न्युद्देशेन प्रदास्यमानं छागसम्बन्धि यद्धविः वपाख्यं मेदोरूपं तत्प्रेष्य होता यक्षद् अग्निं छागस्य वपायाः मेदसो जुषतां हविर्होतर्यज इति प्रैषेण प्रकाशय इत्यर्थः। अत्र यद्यपि अग्नये छागस्य वपाया मेदसः प्रेष्य इत्येव कल्पसूत्रेषु दृश्यते, न तु हविष इत्यपि, तथाविधः प्रैषो भाष्योदाहरणात् क्वचित् शाखायां ज्ञेयः इति तत्र उक्तं। नाम एतावत् पर्यन्तः भागः व्याख्यायाः अस्माभिः पठितः इति। अस्माकं क्रमे कारकप्रकरणस्यास्य 32 पाठः सम्पन्नः अभूत्। अधुना तावत् कारकप्रकरणस्यास्य 33 पाठः अस्माकं क्रमे आरब्धो भवति। व्याख्याम् अनुसरामः। व्याख्यायां किमग्रे उक्तं वर्तते इति। तत्र उच्यते मेदशब्देन वस्त्रखण्डतुल्यो मांसविशेषः उच्यते। पश्यन्तु, नाम मेदशब्देन उदाहरणे मेदस् इति यः शब्दः उक्तः वर्तते खलु, सः कः इति व्याख्यातुः मतानुसारम् अहम् अधुना व्याख्यानं कथयन् अस्मि। पश्चात् अत्र व्याख्यान्तरम् अपि भवति इत्येतस्मिन् विषये वयम् अग्रे
कांश्चन ग्रन्थे अनुक्तान् विचारान् व्याख्यात्रा च अनुक्तान् विचारान् अपि श्रोष्यामः। तान् विचारान् अहं स्वपक्षात् कथयिष्यामि किञ्चित् अत्र। एवं खलु? नाम किं कथयति व्याख्या पश्यन्तु। मेदशब्देन वस्त्रखण्डतुल्यः मांसविशेषः उच्यते इति। एवं खलु? नाम मांसविशेषस्य प्रकृते ग्रहणं भवति इति भावः। नाम छागः नाम पशुविशेषः। केचन तथा वेदमन्त्राणां व्याख्यानं कुर्वन्ति। वेदमन्त्रः एव अस्ति अयमपि, छागस्य हविषो वपाय मेधसः प्रेष्य इति। यत् छागस्य वपा अर्थात् तस्य चर्मविशेषः, तच्चर्मणि विद्यमानं मेधः अर्थात् चर्मणः अन्तः अपि विद्यमानः सुकोमलं मेधः, सुकोमलं चर्म, स्निग्धं चर्म, तथा स्निग्धं कोमलं भवति, वस्त्रखण्डतुल्यं भाति तत् छागं हत्वा तस्य हननं कृत्वा तस्य विदीर्णं कृत्वा तस्य शरीरात् तस्य खण्डस्य ग्रहणं कृत्वा तदग्नौ स्थापनीयं, यागः कर्तव्यः, सः यागः भवति। एतादृशाः अपि केचन जनाः सन्ति ये वेदमन्त्राणाम् इत्थं व्याख्यानं कुर्वन्ति, इदं वैदिकम् अस्ति इति मन्वते, तद्वैदिकम् एव वर्तते इति कृत्वा तत् कर्म धर्मकर्म वर्तते इति च प्रतिपादयन्ति। तेषां मते स्वर्गकामः पशुना यजेत इत्युच्यते। स्वर्गस्य इच्छां यः करोति सः पशुद्वारा यज्ञं कुर्यात्, स्वर्गः लभ्यते इति ते प्रतिपादयन्ति। परन्तु मित्राणि, अत्र भिन्ना दृष्टिः अपि अस्ति। इदं विवादितं स्थलमस्ति इति अहम् आदौ एव कथयामि। तथापि विवादः भवतु, नाम विवादः अपि कर्तव्यः। धर्माधर्मस्य निर्णयाय विवादः अपि कर्तव्यः अस्माभिः। तत्र तूष्णीकैः नैव भाव्यं, विमर्शः कर्तव्यः। एवं खलु? पश्यन्तु, सर्वादौ तावत् कस्यचित् प्राणिनः हननं कृत्वा स्वर्गस्य प्राप्तिः स्यात् इति अवधारणा कियती उचिता वर्तते, कियती न इत्यत्रैव विमर्शः करणीयः। अहिंसा परमो धर्मः भवति। आम्, कस्यचित् दुष्टस्य कृते दण्डः, हिंसस्य अथवा हिंसकस्य पशोः कृते सः अस्मानेव मारणं करोति चेत् तस्य मारणं वरं युज्यते। परन्तु यः पशुः अस्माकं कृते उपयोगी अस्ति, यस्य शरीरात् ऊर्णलाभः भवति, क्षीरं सः ददाति, सः यदा कदापि स्वाभाव्येन मरणं प्राप्नोति तस्य विविधानि अङ्गानि, तस्य शृङ्गं वा तस्य खुराः वा अस्थीनि वा मानवस्य उपयोगाय एव भवन्ति। मानवः तेषां बहुविधानि वस्तूनि निर्माति। परन्तु सः जीवावस्थायामेव हननीयः इति न अस्माकं धर्मः। आत्मनः प्रतिकूलानि न परेषां समाचरेत् इति वदामः। अस्माकं कृते यत् प्रतिकूलं भवति तद् अन्यैः सह अस्माभिः आचरणं न क्रियते इति यदि कथयामः तर्हि ते जनाः कथयन्ति तथा नास्ति भोः, एतेन पशुः अपि स्वर्गं प्राप्नोति, होता यः अस्ति, यः एवं रीत्या यागं करोति, सः अपि स्वर्गं प्राप्नोति इति ते कथयन्ति।
परन्तु तथा नास्ति। एतस्य चिन्तनस्य बीजं जैमिनेः शास्त्रं वर्तते इति कथयन्ति ते। परन्तु जैमिनेः मीमांसादर्शनस्यापि व्याख्याभेदेन बहवः आचार्याः प्रतिपादयन्ति जैमिनेः अभिप्रायः छागादिहननस्य नास्ति। एवं खलु। यतोहि जैमिनिः यस्य वेदव्यासस्य शिष्यः आसीत् सः वेदव्यासः स्वयमेव महाभारते कथयति, बीजैः यष्टव्यं नो झागं हन्तुमर्हतः। अर्थात् पुरातनानि बीजानि यानि भवन्ति तैः बीजैः भवद्भिः यज्ञः कर्तव्यः। छागादिनां हननं कर्तुं भवन्तः नैव शक्नुवन्ति, इदं कार्यं सम्यक् नास्ति। एतादृशपशुबलेः निषेधः अस्माकं शास्त्रे तत्र तत्र पर्याप्ततया लभ्यते। एवं खलु। अयं तु छागस्य विषयः अस्ति। केचन वेदभाष्यकाराः गोः हननं कृत्वा गवा बलिदानं कर्तुं, गवा होमः कर्तव्यः, गवा यज्ञः कर्तव्यः इत्यपि प्रतिपादयन्ति केचन। परन्तु तत् न खलु युक्तं भवति। कथं वा वयम् अङ्गीकर्तुं शक्नुमः? सहृदयः जनः, करुणारूपः जनः एवं सर्वथापि अङ्गीकर्तुं नैव शक्नोति। भवन्तः प्रसिद्धां घटनां श्रुतवन्तः स्युः। इतिहासे महापुरुषः एकः अभूत्, महात्मा बुद्धः। सः वैदिकः आसीत्, वैदिककुलोत्पन्नः आसीत्, उत्तमः आसीत्। न सर्वदापि उत्तमत्वमेव तस्य। पश्चात् सः निरीश्वरवादी जातः, वेदविरोधी जातः। तत्र कारणम् इदमेव आसीत्। केचन जनाः पशून् कर्तयित्वा, छागादीन् कर्तयित्वा तेषां यागे होमं कुर्वन्तः आसन्। बुद्धः ततः गच्छन्नासीत् मार्गे। सः पृष्टवान्, किं भोः, हिंसा कर्म इदं कुतः भवद्भिः क्रियते? तर्हि तैरुक्तं, भोः एषा हिंसा नास्ति, वैदिकी हिंसा न भवति। हिंसा भवता दृश्यते, परन्तु अत्र उभयोरपि कल्याणं वर्तते। यजमानस्यापि कल्याणं वर्तते, ततश्च पुरोहितस्यापि कल्याणं वर्तते। छागस्तु स्वर्गं गच्छत्येव इति उक्तवन्तः। परन्तु बुद्धस्य महती अश्रद्धा। ते एतमेव मन्त्रं, किं छागस्य हविषावपाय मेधसः न ब्रूहि इत्यादीन् मन्त्रानादाय एव ते प्रमाणं प्रस्तुतवन्तः। एवं भवति। परन्तु तस्य तु तत्कर्मणि महती अश्रद्धा। नैव वेदान् त्यजामि। भवताम् ईश्वरः यदि कथयति, ईश्वरमेव त्यजामि, ईश्वरः नास्त्येव इत्येव प्रतिपादयामि यदि अयमेव धर्मः। तर्हि सः ततः विमुखः सन् स्वकीयं पृथकेव सम्प्रदायम् उत्थापितवान्, आरब्धवान्। बौद्धसम्प्रदायः विश्वस्मिन् प्रसिद्धः अभूत्। तैः सह अस्माकं मतभेदाः वर्तन्ते। ते ईश्वरं नाङ्गीकुर्वन्ति, तथापि नितान्तम् अहिंसावादिनः भवन्ति इति तु तेषां वैशिष्ट्यं। परन्तु तेषां दृष्टौ अपि अहिंसायाः सैव परिभाषा, नाम आततायी यदि कोऽपि वर्तते तस्य नाशनं, तं विरुद्ध्य शस्त्रास्त्रप्रयोगः। अधर्मः न, हिंसा न, सः धर्मः। परन्तु यः दोषमेव न करोति, यः कोऽपि वा जीवः भवतु, तस्य हननं हिंसा वा कुतः कर्तव्या इति उच्यते। अतः तत्र अधुनापि लोके तादृशाः वर्तन्ते, आत्मानं वैदिकं मन्यमानाः, ये एताम् अवधारणाम् अतीव दार्ढ्येन परिपालयन्ति, आचरन्ति च। किं? छागान् घ्नन्ति, छागानां चर्मभिः यागं कुर्वन्ति। पश्यन्तु, व्याख्यातुः
पङ्क्तिः प्रमाणमस्ति। अधुनापि वर्तन्ते भारते तादृशाः ब्राह्मणाः ये स्वयं हस्तेन छागं कर्तयन्ति, यागं कुर्वन्ति। परन्तु मम तु परामर्शः एष एव यत् छागः तत्र न हननीयः, सः न धर्मः। अत्र भवन्तः सायणाचार्यं पश्यन्ति, आदिगुरुं शङ्कराचार्यं पश्यन्ति, महिधरं पश्यन्ति, अन्यान् वा कांश्चन आचार्यान् पश्यन्ति। एते सर्वेपि अत्र छागहननपरां पशुबलिपरां वेदे यागे पशुहननं कृत्वा तच्चर्मणा यागपरम्परां समर्थयन्ते। शङ्कराचार्यपरम्परायां तु अधुनापि अनेकः मीमांसकः तादृशः वर्तते, सः एतत् कर्म स्वयं स्वहस्तेन करोति। परन्तु मित्राणि, वयं कदापि एतादृशं कर्म न कुर्याम। मम दृष्टौ, मम मते अथवा केषाञ्चित् अन्येषामपि आचार्याणां मते अयम् अधर्मः, अयं समीचीनः विषयः न, समीचीनं कर्म न। सम्यक् एतं क्रमविरुद्ध्य ऐतिह्ये एकः महापुरुषः अभूत्, यस्य नाम स्वामी दयानन्दसरस्वती महोदयः इति। दयानन्दसरस्वती महोदयः एतादृशानां मन्त्राणाम् आयुर्वेदसम्मतम् अर्थं कृतवान्। विविधैः ब्राह्मणारण्यकादिभिः ग्रन्थैः प्रामाण्यं प्रदाय, भोः छागस्य, वपा इत्यस्य, मेदस् इत्येतस्य च इत्येतेषां शब्दानाम् अर्थान्तराणि अपि सन्ति। एते एव अर्थाः तत्र ग्राह्याः इति नास्ति भोः। अतः तदनुयायिनः बहवः अत्र प्रकारान्तरेण अर्थं कुर्वन्ति। स्वामिदयानन्देनापि एतादृशः अर्थः, छागकर्तनपरः, छागहिंसापरः अर्थः न कृतः वर्तते। तत्र सः आयुर्वेदस्य उदाहरणं यच्छन्, नाम तदनुयायिनः बहवः आयुर्वेदस्य उदाहरणं यच्छन्तः कथयन्ति। छागस्य नाम कोऽर्थः? छाग्याः इदं छागं, तद्धितशक्तिः अस्ति तत्र। भवन्तः तद्धितम् अग्रे पठिष्यन्ति। छाग्याः इदं छागं, तस्य छागस्य। समीचीनं। तत्र छाग्यः इदमित्येतस्मिन् अर्थे छागी एतस्मात् अणप्रत्ययः भवति। छागी इति शब्दः पुंवद्भावं प्राप्नोति, छागी इति गच्छति, छाग इति अवशिष्यते। अग्रे पठिष्यते तत्सर्वमपि विधानं। छाग अण, गकारोत्तरवर्तिनः अकारस्य लोपः भवति यस्य चैतन्येन, छाग आ, छागम्। छाग्यः इदं किम् इति चेत् क्षीरं, क्षीरस्य विशेषणं तत्। छाग्याः यत् क्षीरं भवति तदर्थम् इदं प्रयुक्तं वर्तते। आयुर्वेदं भवन्तः पठिष्यन्ति चेत् तत्र स्वास्थ्यलाभदृष्ट्या छाग्याः क्षीरार्थे छागशब्दः, नाम छागस्य इदं छागम्, एवं छागमिति पदम् असत्कृत् प्रयुक्तं वर्तते। तदस्माभिः द्रष्टव्यम्। अतः प्रकृते अपि तदेव अङ्गीक्रियते कैश्चित्। छाग्याः वपा, छागस्य वपा, नाम छागस्य नाम क्षीरस्य, नाम छाग्याः यत् क्षीरं तस्य वपा, वपा नाम धारोषणभूता, तत्र स्थूल, नाम क्षीरापेक्षया स्थूलप्रकारभूता, यत् क्वथनानन्तरं क्षीरस्य उपरि तिष्ठति, भाषायां मलाई इति कथयन्ति, सा वपा अस्ति। मेदः किं? तस्यां वपायामपि
अतीव स्निग्धः भागः, सुकोमलः भागः यः वर्तते, निमिदा स्नेहनेन स्नेहः यत्र आधिक्येन वर्तते तत् मेदः अस्ति। अतः छागस्य नाम क्षीरस्य वपा या वर्तते तस्याः यद् मेदः वर्तते तेन मेधसा प्रेष्य अथवा अनुभ्रूहि अथवा अग्नौ तद् छागस्य विकारभूतं वपाभूतं मेदः अग्नौ प्रक्षिप्य यागं कुरु इति अर्थं केचन अत्र कुर्वन्ति। तर्हि पश्यन्तु कियन् उत्तमः अर्थः वर्तते। एवं खलु छागः न हननीयः, छागस्य मारणं न कर्तव्यं, परन्तु अत्र अर्थान्तरं भवति। अतः एतादृशाः उत्तमाः अर्थाः अपि कैश्चित् विद्वद्भिः तत्र क्रियन्ते। समीचीनम्। इति अत्र कश्चन विशेषः वर्तते। सम्यक्। अतः यत् एवं रीत्या समन्वयनस्य अपेक्षा वर्तते। अन्यथा अहं वर्तमानकालस्य चर्चां करोमि यदि बाह्यस्य परिवेशस्य, प्रायशः सर्वोऽपि परिवारः भ्रष्टः जायमानः अस्ति। ब्राह्मणानां परिवारे अपि शुचिता न दृश्यते। स्वयं ब्राह्मणाः मांसाहारिणः सम्पन्नाः सन्ति। अरे वेद एव कथयति, वेदे एव तादृशानि उदाहरणानि सन्ति। वेदे एव पशुमारणम् अस्ति, वयं तु कुतो न कुर्याम। अतः छागो वा भवतु, मेषो वा भवतु, अजो वा भवतु, सूकरो वा भवतु, कुक्कुटो वा भवतु, किमुत गामपि न त्यजन्ति। यत् किमपि पुरतः आगतं तत् खादन्ति, अधर्मम् आचरन्ति, वृथा पीडां यच्छन्ति। तेन जीवने बहुविधाः क्लेशाः उत्पद्यन्ते। सः मानवः कदापि सुखी न भवति। हिंसया भुक्तम् अन्तः हिंसामेव उत्पादयति। ततः सर्वत्र सार्वत्रिकः क्लेशः उत्पद्यते। एकः देशः अपरं देशं, किमुत देशः देशस्य अन्तः एव एकः जनः अपरं जनं मारयितुम् इच्छति। अन्ततः तस्य तथा मनस्थितिः भवति, सः स्वयमेव मरणम् इच्छति, आत्मानमेव हन्ति। एषा सर्वापि अनिष्टता एतादृश हिंसाकार्येण लोके प्रसृता वर्तते। शाकाहारः आत्मबलदो न भवति इति नास्ति। अस्माकम् अन्तःकरणस्य तत्र परिवर्तनं नाम अन्तःकरणस्य शक्तिमत्वम्, अन्तःकरणे शक्तिमत्वं नोत्पादयति इति नास्ति। बहवः महापुरुषाः अस्माकम् इतिहासे अभूवन् शाकाहारिणः सन्तः अतीव महान्ति वीरतायुक्तानि कार्याणि कृतवन्तः सन्ति। अतः तादृशानाम् अवश्यमेव अस्माभिः अनुसरणं कर्तव्यं, धर्मेण पथा गन्तव्यम्। एतादृशी हिंसा, पशुहिंसा त्याज्या। एवं खलु इति प्रसङ्गवशात् ईषदुक्तं। वस्तुतः भवन्तः सुधियः श्रोतारः सर्वेपि मम एभिः वचनैः सन्तुष्टाः नापि स्युः, परन्तु मन्ये केचन वा अत्र सन्तुष्टाः स्युः अपि। ये सन्तुष्टाः सन्ति, ये इतः किञ्चित् गृहीतुम् इच्छन्ति ते अवश्यं गृह्णीयुः। कक्षायां छात्राणां नूनमेव अहिंसापरकम् एव व्याख्यानम् अस्य उदाहरणस्य कृत्वा तेषां धर्मे स्वाभिमानं वर्धयन्तु। तेषां कुतश्चिदपि इत्थं न स्यात् अस्माकं वैदिकवाङ्मये एतादृशम् अमानवीयं कार्यम् अपि निर्दिष्टं वर्तते इति। वस्तुतः विडम्बना एषा जाता, यः यथा रूपेण, यः यथा येन प्रकारेण स्वस्य सम्प्रदायस्य पोषणं कर्तुम् इच्छति, अभीष्टानां सिद्धान्तानाम् उपस्थापनं कर्तुम् इच्छति, सः जनः तेन प्रकारेण वेदमन्त्राणाम् अर्थं कर्तुम् आरब्धवान्।
परन्तु अस्तु, तत्र किमपि तत्त्वमस्ति, वैज्ञानिकं तत्त्वम् अस्ति, अवश्यं मन्त्रार्थाः कर्तव्याः, क्लेशो नास्ति। परन्तु यत्र मानवीयतायाः एव हननं स्यात्, प्राण्यन्तरस्य च कष्टमुत्पन्नं स्यात्, तादृशमन्त्रकरणेन, तादृशवेदार्थकरणेन किं वा प्रयोजनं भोः? भवन्तः महीधरस्य गणानां त्वा गणपतिं हवामहे इत्यादिमन्त्रस्य भाष्यं यदि पश्यन्ति, तर्हि सः महापुरुषः तत्र अतीव दुष्टं व्याख्यानं करोति। यजमानस्य पत्नी किमपि अतीव अनिष्टं, यागे नग्ना सति अश्वस्य वीर्यम् आकृशन्ति, तिष्ठेत्, अनिष्टं दुष्टं तत्र आचरणं, नाम तद् यत् व्यावहारिकमेव नास्ति तादृशं तत्सर्वं वदति सः। तत्सर्वं कथं वा युज्यते भोः? मैक्स् मूलर् आगच्छति कश्चन, सः यथा इच्छति तथा व्याख्यानं करोति। कस्यचित् कृते छागः रोचन्ते, सः छागं कर्तयित्वा तस्य भक्षणार्थपरकं व्याख्यानं करोति। एतत् सर्वं न युज्यते। अस्माभिः अन्तःकरणस्यापि श्रोतव्यं। किं यद् विधानं मया क्रियमाणमस्ति अथवा यदुच्यमानमस्ति तद् मय्येव केनापि यदि स्थाप्येत, तर्हि किमहं तत् सोढुं शक्नुयाम्? आम्, सर्वासु परिस्थितिषु एष विषयः नापि युज्येत। कुतः? यतोहि केचन तावत् कानिचन विधानानि तावत् लोके अपेक्षितानि भवन्ति। यतः दण्डः देयः, परन्तु कस्मै देयः? दुष्टाय देयः। यः तु आदौ एव उत्तमः वर्तते तस्मै दण्डः कुतः भोः? वा न वा इत्यस्ति कश्चन विशेषः। अत्र केचन एवमपि कुतर्कं कुर्युः भवद्भिः सह। किं भोः, हिंसा न कर्तव्या इत्युच्यते। शाकाहारे अपि हिंसा एव भवति खलु इति चेत् अत्र संक्षेपेण वदामि। शाकेषु जीवः भवति सत्यं, परन्तु वर्धमानं यत् शाकं वर्तते तस्य पत्राणाम् अथवा शाकविशेषस्य आयुषः पूर्तेः अनन्तरं तस्य बीजानाम् उपभोगे दोषः नास्ति। कुतः? यतः बीजेषु पत्रेषु अपि जीवावस्था भवति, परन्तु सा जीवावस्था सुषुप्त्यवस्थायां भवति। नाम सः जीवः सुषुप्त्यवस्थायां भवति। सुषुप्त्यवस्था नाम तत्र जीवस्य सा स्थितिः यत्र जीवेन पीडा नानुभूयते। अणुसदृशाः अपि जीवाः भवन्ति, ते पीडायाः अनुभूतेः बहिः भवन्ति। तेषां पीडा एव न भवति, तर्हि तेषाम् उपभोगे दोषोऽपि न भवति इत्यपि विदुषां शास्त्रसम्मतः कश्चन पक्षः वर्तते। परन्तु यस्तु प्राणधारी कर्तनादिना विकलतां प्राप्नोति, कष्टं प्राप्नोति, अश्रुपातं करोति अथवा क्रन्दनं करोति, सा तु नितान्तं हिंसा अस्ति भोः। समीचीनम् इति अस्ति कश्चन विशेषः अत्र। सम्यक् किञ्चित् अधिकम् उक्तं क्षन्तव्यः, तथापि कदाचित् भवताम् इदं प्रयोजनाय स्यात् इति अहं विश्वसिमि। अग्रे गच्छामः। व्याख्याता कथयति, अनुब्रूहि वेति कथयति, अग्नये हविषो वपाया मेधसो अनुब्रूहीत्युदाहरणं कथयति। अर्थं कथयति, हे मैत्रावरुण, अग्न्युद्देशेन प्रदास्यमानं छागसम्बन्धी यद्धविः वपाख्यं मेदो रूपं तत् पुरोनुवाक्यया प्रकाशय इत्यर्थः इति उदाहरणस्य अर्थः उच्यते। कथयति, प्रेष्यब्रुवोः किं नाम प्रेष्य नाम एतद् प्रौ सर्वपूर्वक इष अपि च ब्रू इति अनयोः धात्वोः योगे एव इदं भवति इत्युच्यते। कथयति, अग्नये छागस्य हविरवपां मेदो जुहुदिः
अत्र प्रौसरपूर्वक ईषधातोः प्रसङ्गः नास्ति, न च ब्रूहि इत्यस्य प्रसङ्गः अस्ति। सम्यक्। अतः प्रकृते प्रेष्यति क्रियापदमस्ति लोटि मध्यमपुरुषे एकवचने, एवमेव ब्रूहि इत्यपि क्रियापदमस्ति लोटि मध्यमपुरुषे एकवचने, परन्तु अत्र तु जुहिदिः नाम प्रत्युदाहरणे तु जुहुधिः इति उदाहरणमस्ति, इति क्रियापदमस्ति। अतः प्रकृते हविः वपां मेदः इति द्वितीया एव भवति। हविः इति नपुंसकलिङ्गे भवति, हविषशब्दः तस्य द्वितीया विभक्तेः एकवचने हविः इत्येव रूपं भवति। वपाम् इति द्वितीया विभक्तेः एकवचनं भवति। मेदः इति अपि द्वितीया विभक्तेः एकवचनं भवति। अत्र षष्ठी न भवति, नाम कर्मणि षष्ठी कर्मणि विभक्तिविधायकं खलु इदं सूत्रम्। अतः कर्मणि षष्ठीविभक्तिः अत्र न भवति इति भावः। समीचीनं। ततः अग्रे कथयति हविषः किम् अग्नये गोमयानि प्रेष्य एवं खलु। अत्र हविर्पदार्थः नास्ति, अत्र गोमयम् अस्ति। गोमयमत्र हविस्त्वेन न स्वीकृतं वर्तते। अतः प्रकृते द्वितीयैव भवति इति भावः। देवतासम्प्रदाने किं माणवकाय पुरुडाशं प्रेष्य, अत्र देवताय न दीयते, माणवकः कश्चन वर्तते तस्मै दीयते। अतः माणवकाय पुरोडाशं प्रेष्य, अतः पुरोडाशम् इति कर्मणि द्वितीयैव भवति, षष्ठी न भवति इति भावः। सम्यक्। अग्रे कथयति हविषः प्रस्थितत्वविशेषणे प्रतिषेधो वक्तव्यः इति किञ्चन वार्तिकमत्र पठ्यते इति कथयति। हविषः प्रस्थितत्वविशेषणे प्रतिषेधो वक्तव्यः। इन्द्राग्निभ्यां छागस्य हविर्वपां मेदः प्रस्थितं प्रेष्य इति। नाम मेदः तत्र हविषः हविः इत्यस्य यदि प्रस्थितशब्दोऽपि विशेषणत्वेन वाक्ये प्रयुक्तः वर्तते तत्र कर्मणि षष्ठी न, तत्र द्वितीयैव हविः वपां मेदः इत्येवं द्वितीयैव तत्र भवति इति भावः। सम्यक्। कथयति प्रस्थितम् इति अव्यक्तमित्यर्थः। प्रस्थितमित्यस्य अर्थः कः? अव्यक्तम् इति स्पष्टतया कथयन्नस्ति। सम्यक्। इति एतावान् विशेषः एतत् सूत्रगतः भवति। सम्यक्। अग्रे अत्र सूत्रम् अधुना अस्माभिः पठनीयं वर्तते। तच्च सूत्रं भवति एवं। कृत्वोऽर्थ व्याख्याता इङ्गितं करोति, मूले द्रष्टव्यं। कृत्वोऽर्थप्रयोगे कालेऽधिकरणे इत्यस्ति। तत्र कथं विग्रहः नाम आदौ पदपरिचयं प्राप्नुमः। कृत्वोऽर्थप्रयोगः इति प्रथमाविभक्तेः एकवचनान्तं भवति। तस्मिन् कृत्वोऽर्थप्रयोगे सम्यक् एवं खलु। तत्र कृत्वोऽर्थः इत्यत्रापि तत्र विग्रहः कर्तव्यः। कृत्वसुच् अथवा कृत्वस्, वस्तुतः मूलतः प्रत्ययः कः भवति? कृत्वसुच्। प्रत्ययः तस्य अवशेषः कः भवति? कृत्वस्। अर्थः येषां ते कृत्वोऽर्थाः इति बहुव्रीहि। कृत्वोऽर्थानां प्रयोगः कृत्वोऽर्थप्रयोगः इति तत्पुरुषः। कृत्वोऽर्थप्रयोगे नाम बहुव्रीहि गर्भतत्पुरुषसमासो अत्र भवति इति भावः। सम्यक्। बहुव्रीहि गर्भषष्ठी तत्पुरुषसमासो भवति। व्याख्याता कथयति कृतोर्थानामिति। कृत्वसुच् प्रत्ययस्य अर्थः एव अर्थः येषां ते कृत्वोर्थाः। कृत्वोर्थप्रत्ययस्य चर्चा अस्माकं नूतना नास्ति। सन्धिप्रकरणे अपि वयं कृत्वोर्थस्य चर्चां कृत्वा आगतः स्मः। द्वित्रिश्चतुर्भ्यः कृत्वसुच् द्विस्त्रिश्चतुर्भ्यः कृत्वोर्थः इति किमपि
तत्र पठितमासीत् खलु द्विः करोति अस्तु कथयति तेषां प्रयोगित्यर्थः कथयति शेषे षष्ठी इति मूले पश्यन्तु सूत्रार्थमेकवारं पठामः कृतोर्थानां प्रयोगे कृतोर्थानां प्रयोगे कालवाचिन्यधिकरणे शेषे षष्ठी स्यात् इत्युच्यते कथयति दिवस्तदर्थस्य इत्यादि पूर्वसूत्रे विच्छिन्नमपि शेषग्रहणं मण्डूकप्लुत्या इहानुवर्तते व्याख्यानवरा तत्र शेषग्रहणम् अनुवर्तते मध्ये द्वित्रेषु सूत्रेषु शेषग्रहणस्य सम्बन्धः नासीत् तदनुपदमेव उक्तं परन्तु तत्र अनुवर्तते मण्डूकप्लुत्या अनुवर्तते व्याख्यानात् व्याख्यानं च लक्ष्यानुरोधेन भवति सम्यक् अपि च संख्यायाः क्रियाभ्यः वृत्तिगणने कृत्वसुचु इति एतेन कृत्वसुचुप्रत्ययः क्रियते पूर्वं श्रुतमस्ति अस्माभिः पठितमस्ति अपेक्षितं चेत् तत्र अष्टाध्याय्यां कौमुद्यां वा अस्य सूत्रार्थं दृष्ट्वा आगन्तुं शक्यते व्याख्यात्रापि चर्चा अग्रे करिष्यते अस्तु उदाह्रियते पञ्चकृत्वो न भोजनम् इति कालवाचिनि अधिकरणे शेषे षष्ठी स्यात् इत्युक्तम् इत्यपि स्मर्तव्यम् कथयति पञ्चकृत्वो भोजनं कथयति पञ्चवारं वस्तुतः अधिकरणीभूतं यदहः वा तत्सम्बन्धि भोजनम् इत्यर्थः इति अर्थो भवति वा नाम दिवसे पञ्चवारं भोजनम् इति भावः इति उदाहरणस्य अर्थः इतोपि सरलतया कथयामि यदि कथयति संख्यायाः क्रियाभ्यः वृत्तिगणने कृत्वसुचु इति तर्हि अन्नः इति षष्ठी अस्ति एतेन सूत्रेण विधीयते कथयति इह षष्ठ्याः शेषे पुनर्विधानान्न समागः मानव षष्ठी या वर्तते तस्याः षष्ठ्याः शेषे पुनः विधानसामर्थ्यात् समासो न भवति वा कुतः प्रतिपदविधाना षष्ठी न समस्यते इति पूर्वं व्याख्यायाम् उक्तत्वात् मूले तु अग्रे वक्ष्यते अग्रे उच्यते द्वितीयम् उदाहरणमस्ति मूले द्विरह्नो भोजनं नाम अह्नः द्विः भोजनम् अथवा द्विः अह्नः भोजनम् इत्युच्यते तत्र अह्नः इति षष्ठी विभक्तिः भवति एतेन सूत्रेणैव भवति एवं खलु अग्रे कथयति शेषे किं द्विरह्न्यध्ययनं कथयति द्विस्तिश्चतुर्भिः शुचि इति कृतोर्थे शुच द्विः अहनि अध्ययनम् अत्र अहनि इति सप्तमी अस्ति न तु षष्ठी वर्तते कथयति अत्र अधिकरणस्य विवक्षितत्वात् सप्तम्येव न तु षष्ठी अधिकरणस्य विवक्षा अत्र भवति मानव तत्र अधिकरणीभूतं यद् अहः तत्सम्बन्धि अध्ययनम् इति अर्थः न भवति सम्बन्धविवक्षा नास्ति अधिकरणम् अधिकरणत्वेनैव अत्र स्वीक्रियमाणं वर्तते यः कोऽपि सम्बन्धः अत्र न विवक्षितः वर्तते अतः सप्तमी भवति इति सप्तम्येव न तु षष्ठी इत्युच्यते सम्यक् इति अस्ति अत्र कश्चन विशेषः सूत्रे सम्यक् इदानीम् अग्रिमं सूत्रं वयं पठामः अग्रे सूत्रं वर्तते कर्तृकर्मणोः कृती इति पूर्वम् असकृतिं सूत्रं श्रुतं व्याख्यासु प्रागपि अस्य सूत्रस्य तत्र श्रवणम् अभूत् इदानीं पठामः अपि च सूक्ष्माः सैद्धान्तिकाः विचाराः व्याख्यायाम् अत्र पठिष्यन्ते
जागरूकैः दत्तचित्तैः सूत्रम् इदम् अवगन्तव्यं। सर्वमपि यद्यपि दत्तचित्तैः अवगन्तव्यं भवति, अत्र विशेषेण प्रत्युदाहरणे काचित् चर्चा अस्ति। अपेक्षिता चर्चा तु कर्तव्यैव। यतः उद्ग्रन्थविषयः आरप्स्यते तत्र अहं स्वयमेव सूचनां दास्यामि। ततः आरभ्य अस्माभिः श्रवणं यथा सामर्थ्यम् अवगमनं च कर्तव्यम्। आम्, कर्तृकर्मणोः इति षष्ठीविभक्तेः द्विवचनान्तं भवति। कर्ता च कर्म च कर्तृकर्मणि तयोः कर्तृकर्मणोः सम्यक्। तत्र कृति इति सप्तम्यन्तं पदं भवति। सप्तमी विभक्तेः एकवचनान्तं पदं भवति। सम्यक्। ततः व्याख्याता किं कथयति पश्यामः। आम्, कृतप्रत्यये अप्रयुज्यमाने सति इत्यर्थः। परन्तु अत्र किं किम् अनुवर्तते तदपि द्रष्टव्यम्। षष्ठी षेठे इत्यतः षष्ठी इत्यनुवर्तते, अनभिहिते इत्यपि लभ्यते। कथयति कृतित्यस्य अर्थः कृतः व्याख्यातः किं कृत्प्रत्यये प्रयुज्यमाने, केवलः कृत्प्रत्ययस्तु न प्रयुज्यते, एवं खलु। कृतप्रत्ययस्तु कस्माच्चित् शब्दात् विधीयते, अतः कृदन्तशब्दप्रयोगे इति पठनीयं। कृदन्तशब्दप्रयोगे सति इति अर्थः अत्र अवगन्तव्यः। सम्यक्। अग्रे कथयति फलितमाह कृद्योग इति कथयति। सूत्रार्थः द्रष्टव्यः। कृद्योगे नाम कृदन्तयोगे कर्तरि कर्मणि च षष्ठी स्यात्। कर्तरि अपि च कर्मणि षष्ठी विभक्तिः भवति। एतावता अस्माभिः कर्मणि षष्ठी पठिता। एषा अत्र कर्तरि अपि षष्ठी विधीयते। तर्हि कर्तरि प्रथमा वा तृतीया वा एव न भवति, परन्तु षष्ठी विभक्तिः अपि भवति इति अत्र उच्यते। सम्यक्। कथयति तत्र कर्तर्युदाहरति कृष्णस्य कृतिरिति वा न भावे स्त्रियाम् उक्तिन् मूले पश्यन्तु। कृष्णस्य कृतिः कोऽर्थः? कृष्णकर्तृका सृष्टिरित्यर्थः। नाम कृतिः नाम सृष्टिः। तस्याः सृष्टेः कर्ता कः? कृष्णः वर्तते। कृष्णः अत्र कर्ता वर्तते। तर्हि कृति इति यत् पदं वर्तते तत् कृदन्तं वर्तते। तिन् इति प्रत्ययः तस्य ति इति अवशिष्यते, सः अन्ते वर्तते। अतः कृष्णः यः कर्ता वर्तते तस्मिन् कर्तरि षष्ठी विभक्तिः भवति। अन्यथा कृष्णः कृतिः इति अनिष्टं रूपं भवति स्म यदि प्रथमैव अत्र स्यात्। तर्हि कर्तरि षष्ठी एषा विभक्तिः वर्तते इति कृत्वा कृष्णस्य कृतिः इत्युच्यते। सम्यक्। ततः अग्रे कथयति कर्मण्युदाहरति। जगतः कर्ता कृष्णः इत्यस्ति। कथयति जगतः इति कथयति जगत्कर्म सृष्ट्यनुकूलव्यापारवान् इत्यर्थः। जगत्कर्म वर्तते, सृष्ट्यनुकूलं सृष्टिजनकक्रियावान् इति भावः। तर्हि प्रकृते किं कर्म? जगत्कर्म वर्तते। केन कृता योगः वर्तते इति कर्त्रा इति त्रिजन्तं वर्तते, खलु। अतः अस्य त्रिजन्तस्य योगे अथवा एतेन त्रिजन्तेन योगे जगत् इति यत् कर्म तत्कर्मणि तत्र षष्ठी विभक्तिः भवति इति भावः। सम्यक्। जगतः कर्ता कृष्णः इत्युच्यते वा न वा? ततः अग्रे कथयति। अत्र वार्तिकं वर्तते।
वार्तिकमित्थं वर्तते गुणकर्मणि वेष्यते इत्यस्ति। गुणं चैतत् कर्म च, गुणकर्म तस्मिन् गुणकर्मणि वा इति अव्ययपदं भवति, इष्यते इति क्रियापदं भवति। समीचीनं। नाम गौणं यत् कर्म वर्तते, गुणकर्म नाम अत्र गौणं कर्म उच्यते, तस्मिन् गौणे कर्मणि विकल्पेन इष्यते। किं? षष्ठीविभक्तिः इति भावः। मित्राणि, अस्माभिः तत्र द्विकर्मकधातुपठनवेलायां दुह्याच् पचदण्ड् इत्यादि पठनवेलायाम् अकथितं कर्म इत्येकं पठितं, प्रधानं कर्म इति एकं पठितम्। अकथितं कर्म गौणकर्म भवति इति तत्रैव स्फुटीकृतम्। अतः भवन्तस्तत्र इदं स्मरेयुः इति अहं विश्वसिमि। अत्र सरलता भविष्यति अस्य वार्तिकस्य पठने। देवदत्तः गान्धोक्तिपयः इत्यत्र वयं जानीमः अपादानस्य अविवक्षया कर्मत्वं प्रयुज्यते, कर्मत्वात् द्वितीया भवति गाम् इति। अतः गाम् इति गौः तत्र अकथितं कर्म भवति, अर्थात् गुणकर्म भवति अथवा गौणकर्म भवति। एवं खलु? पयः इति मुख्यं कर्म भवति। तद्वत् अत्रापि नी धातु, तेषु दुह्यादिषु नी इति धातुः भवति, तद्धातोः विषये अत्र उच्यते, सम्यक् कथ्यते गुणकर्मणीति इति। तत्र कृदन्तद्विकर्मकधातुयोगे अप्रधानकर्मणि षष्ठीविकल्पः इष्यते इत्यर्थः। कृदन्तद्विकर्मकधातुयोगे, एवं खलु? अप्रधानकर्म यत् वर्तते, नाम कृदन्तः कृतप्रत्ययः तादृशात् धातोः विहितः भवेत् यः धातुः द्विकर्मकः धातुः भवेत्। तद्योगे सति अप्रधानं यत् कर्म वर्तते तत् कर्मणि षष्ठी विभक्तिः विकल्पेन भवति इति भावः। प्रधानकर्मणि तु नित्यैव षष्ठी इति भावः। अकथितं चेत् इत्यत्र भाष्ये स्थितमेतत्। भाष्ये इदं वचनं स्थितं वर्तते इत्युच्यते। सम्यक् उदाह्रियते। किं? नेता अश्वस्य, मूले पश्यन्तु, नेता अश्वस्य सृग्नस्य सृग्नं वा इत्यस्ति खलु? तर्हि अत्र सृग्नः प्रधानकर्मभूतः नैव, अश्वः प्रधानकर्मभूतः, सृग्नः गौणकर्मभूतः। अश्वं नयति इति वाक्यं यदि अस्ति तर्हि नयति अत्र नी धातोः त्रिजन्तप्रयोगः, त्रिच प्रत्ययः यदि क्रियते तर्हि नेता इति पुल्लिङ्गे प्रथमविभक्ते एकवचने सिद्धं भवति। तर्हि प्रधानकर्म यद्वर्तते अश्वः, तत्र तु नित्यैव षष्ठी, कृतकर्मणः कृति इत्यनेन। गौणकर्म यद्वर्तते सृग्नः, तत्र तु विकल्पेन षष्ठी, अतः नेता अश्वस्य सृग्नस्य इत्यपि वाक्यं भवति, नेता अश्वस्य सृग्नम् इत्यपि भवति। सम्यक् व्याख्याता कथ्यते नेता अश्वस्येति कथ्यते। अकथितं च इत्यत्र ग्रामम् अजान्नयति इत्युदाहरणे अजाप्रधानं कर्म स्मारयन्नस्ति। ग्रामस्तु गुणकर्म इति प्रपञ्चितं प्राक्, इति पूर्वम् अस्माभिः प्रपञ्चितम् उक्तम् इति प्रतिपादितं। तद्रीत्या अत्र अश्वः प्रधानकर्म, सृग्नस्तु गुणकर्मे इति ज्ञेयं। सम्यक् वा न वा इत्यस्ति कश्चन विशेषः। इति तु सूत्रोदाहरणचर्चा, किञ्च तत्र वार्तिकोदाहरणचर्चा च सम्पन्ना। अधुना अत्र मित्राणि दलप्रयोजनमग्रे उच्यमानं वर्तते। कृति इति कुतः उच्यते?
तद् अत्र वक्ष्यते अग्रे। परन्तु प्रत्युदाहरणविचारः यः मूले उक्तः वर्तते, अथवा प्रत्युदाहरणत्वेन यद्वचनं तद्धितयमाभूत् कृतपूर्वीकडम् इति यद् उक्तं वर्तते, तत् प्रत्युदाहरणं सम्यक्तया अवगच्छेम। तदर्थं व्याख्याता अवतरणिकां बध्नन् अस्मान् सुष्ठुतया बोधयन्नस्ति। कथयति स्यादेतत् कृतीति व्यर्थं। नाम कृतीति ग्रहणं कुतः कर्तव्यं भोः, व्यर्थम् इति पूर्वपक्षी कथयति। कर्तृकर्मणोः इत्येव उच्यते। कर्तृकर्मणोः इति यदि उच्यते किमायाति? कर्तृकर्मणि च षष्ठी स्यात् इत्यायाति। कथयति न च तिङ्व्यावृत्त्यर्थं तदिति वाच्यं खलु। तिङन्तेन योगे सति अपि कर्तृकर्मणि षष्ठी विभक्तिः स्यात् इत्येतदर्थं कृति इति ग्रहणं कर्तव्यम् इति यदि उच्यते तदपि न वक्तव्यं। कुतः न वक्तव्यम्? ओदनं पचतीत्यादौ न लोकाव्ययनिष्ठा खलर्थतॄणामिति लादेशयोगे षष्ठीनिषेधादेव षष्ठ्यभावसिद्धेः इति। देवदत्तः ओदनमिति तत्र कर्मरूपः ओदनः वर्तते। ओदनमिति द्वितीयः तत्र श्रूयते। अत्र तु अग्रे सूत्रं पठिष्यते अस्माभिः अचिरेण। किं सूत्रं? तदेव न लोकाव्ययनिष्ठा खलर्थतॄणाम् इति उच्यते। तत्र तस्य सामान्येन अर्थं पश्यामश्चेत् तत्र ल उक अव्ययनिष्ठा, ल तत्र लकारः इष्टः वर्तते। खलर्थ तृन् एतेषां प्रयोगे षष्ठीविभक्तिः न भवति इत्युच्यते। तदेव कथयति लादेशयोगे। नाम लादेशः पचति इत्यत्र लादेशः जातः एव वर्तते खलु। लटः स्थाने तिप् इति लादेशः जातः एव वर्तते खलु। तदग्रे पठिष्यति तिङन्तेषु। सामान्यः परिचयः तु अस्माकं स्यादेव। कथयति निषेधादेव षष्ठ्यभावसिद्धेः। षष्ठ्याः अभावः सिद्धः भवत्येव खलु, वा न वा? कथयति शतेन क्रीतः शत्यः अश्वः इत्यादौ तु अत्र तु एतादृशेषु प्रयोगेषु तु तद्धितप्रत्यय अभिहितत्वात् एव अश्वादेः षष्ठी न भविष्यति। अत्रापि शत्यः अश्वस्य इति न भविष्यति। कुतः? तद्धितप्रत्ययेन अभिहितत्वं भवति अश्वादे। तत्र षष्ठीविभक्तिः न भवति। अनभिहिते एव षष्ठीविभक्तिः एतेन विधीयतेन कर्मणि कर्तृकर्मणोः कृति इत्यनेन इति पूर्वमेव अवोचाम। सम्यक्। कथयति न च देवदत्तं हिरुक्। हिरुक् इति अव्ययं पूर्वं श्रुतं खलु अव्ययप्रकरणे। कथयति न च देवदत्तं हिरु इत्यादौ हिरुगाद्यवयव बोध्यव्रजनक्रियां प्रतिकर्मत्वात् अनेन षष्ठी संज्ञा। कथयति न लोकाव्यय इति निषेधात्। नाम षष्ठ्याः निषेधः देवदत्तं हिरुक् इत्यत्र देवदत्तस्य हिरुक् इति न भवति इति षष्ठ्याः निषेधः न लोकाव्ययनिष्ठः खलर्थतॄणाम् इत्यनेनैव सिद्धो भवति। तत् अनुपदमेव अग्रे वक्ष्यते। सम्यक्। शेषत्वविवक्षायां तु षष्ठ्यत्र इष्यते एव। शेषत्वविवक्षा यदा भवति तदा तु षष्ठीविभक्तिः प्रकृते इष्यते एव। सम्यक्। कथयति एवञ्च परिशेषात् कृद्योगे एव इयं षष्ठी। नाम अवशिष्टं किं तर्हि? कृद्योग एव खलु अवशिष्टो भवति। कृद्योगे एव इयं षष्ठी पर्यवस्यति इति किं कृद्ग्रहणेन इति पृच्छति। अतः कृद्ग्रहणस्य प्रयोजनमेव नास्ति भोः। कृद्ग्रहणं निष्प्रयोजकं वर्तते इति पृच्छति, इति कथयति। इति किं कृति किं? नाम प्रश्नस्य आशयः एतावान् गभीरः वर्तते। अतः प्रश्नाशयम् एव सम्यक्तया अद्य वयं चिन्तयेम। श्वः अत्र यानि समाधानानि उक्तानि सन्ति तानि अग्रिमपाठे द्रक्ष्यामः। सम्यक्। अद्यतनपाठः अत्रैव उपसंहर्यते। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्र
कारकप्रकरणस्यास्य अस्माकं क्रमे एषः 33 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवतु।